नमस्कारः सुप्रभातं स्वागतं समेषां तत्र भवतां शास्त्रा विश्वमहाविद्यालयस्य ऑनलाइन एमए संस्कृतम् इति पाठ्यक्रमे प्रविष्टानां सर्वेषां युष्माकं कुमारसम्भव पाठे हार्दं स्वागतम् अहं व्याहरामि। वयमधुना प्रथमवर्षस्य प्रथमपत्रं कुमारसम्भवम् इत्यस्य प्रोस् पोएट्री न तत्र गद्यपद्यम् इत्येतस्मिन् विषये यूनिट 1 मध्ये कुमारसम्भवे वयं तृतीये सर्गे स्मः। तृतीयसर्गस्य 61तमः श्लोकः समाप्तः, नाम 61 श्लोकाः समाप्ताः। अधुना वयम् अद्य 62तमश्लोकादारभ्य अग्रे यावदवकाशं यथावकाशं पठिष्यामः। नमो नमः। उमापि नीलालकमध्यशोभि विस्रंसयन्ती नवकर्णिकारं चकार कर्णच्युतपल्लवेन मूर्ध्ना प्रणामं वृषभध्वजाय। उमापि नीलालकमध्यशोभि विस्रंसयन्ती नवकर्णिकारं चकार कर्णच्युतपल्लवेन मूर्ध्ना प्रणामं वृषभध्वजाय। पूर्वस्मिन् सन्दर्भे वयं परमेश्वरः अपि स्वस्य ध्यानात् बहिः आगतवान्, जागृतावस्थां प्राप्तवान्। पार्वती अपि परमेश्वरस्य अधिष्ठानं प्राप्तवती। एवं पार्वत्याः सखीद्वयं प्रथमं पुष्पाणि परमेश्वरस्य चरणारविन्देषु निदध्युः। एवं इदानीं पार्वती अपि नमस्कारं करोति इति सन्दर्भः। अत्र उमा अपि नीलालकमध्यशोभि विस्रंसयन्ती नवकर्णिकारं चकार कर्णच्युतपल्लवेन मूर्ध्ना प्रणामं वृषभध्वजाय इति पदच्छेदः। अन्वयः कः? उमा अपि नीलालकमध्यशोभि नवकर्णिकारं विस्रंसयन्ती कर्णच्युतपल्लवेन मूर्ध्ना वृषभध्वजाय प्रणामं चकार इति अन्वयः। प्रोस् आर्डर्। सखीद्वयं परमेश्वरस्य नमस्कारं कृतवती। सखीद्वयं तस्याः द्वे अपि सख्यौ परमेश्वराय नमस्कारं कृतवत्यौ। इदानीम् उमा अपि सापि करोति। उमा अपि नीलालकमध्यशोभि नवकर्णिकारं विस्रंसयन्ती। तस्याः अलकः नाम मस्तके विद्यमानः पूर्वभागे विद्यमानः केशः वा अग्रभागे, मस्तकस्य अग्रभागे ये केशाः भवन्ति तेषां केशानाम् अलकः इति संज्ञा। अतः तत्र नीलं कुन्तलं तत्र अत्यन्तं कृष्णवर्णीयाः भवन्ति केशाः। नीलालकं तन्मध्ये शोभते इति नीलालकमध्यशोभि। किं तन्मध्ये शोभते? नवकर्णिकारं, कर्णिकारपुष्पं। तदपि नवकर्णिकारं, नूतनया विकसितं कर्णिकारपुष्पं। तत् यदस्ति, यदा नमः करोति तदा ततः विस्रंसति, तत् अधः पततीव। नाम एवमस्ति चेत् पुष्पम् अत्रैव भवति। यदा मस्तकम् एवं नमति तदा पुष्पं ततः स्थानात् भ्रष्टं भवति। अतः विस्रंसयन्ती, पुष्पं च्यावयन्ती। एवमेव कर्णच्युतपल्लवेन, तस्याः कर्णे पल्लवान्यपि न्यस्तानि आसन्। तानि पल्लवान्यपि इदानीं च्युतानि, कर्णाति च्युतानि। एवं तिष्ठन् अवस्थायां पुष्पं तत्र तिष्ठति, परन्तु यदा नमस्कारं करोति, मूर्धानं वक्रीकरोति, तदा किं भवति? पुष्पाणि मस्तकतः कर्णतः पतन्त्येव। अतः कर्णातिच्युतेन पल्लवेन तादृशेन मूर्धना, तस्याः मूर्धा कथमासीत्? कर्णच्युतपल्लवः। तेन कर्णच्युतपल्लवेन, कर्णातिच्युतपल्लवेन मूर्धना वृषभध्वजाय परमेश्वराय प्रणामं, नमस्कारं चकार, अकरोत्।
सा नमस्कृतवती नमस्कारसमये तस्याः नीलालकेषु शोभमानं नवकर्णिकारपुष्पं विस्रंसति तत् पुष्पं विस्रंसयन्ती कर्णच्युतपल्लवेन मूर्धना कर्णात् यानि पल्लवानि कर्णे न्यस्तानि आसन् तानि पल्लवानि यथा च्यवन्ति तथा मूर्धना वृषभध्वजाय परमेश्वराय प्रणामं चकार नमस्कारं सा कृतवती इति। उमा आकारान्त स्त्रीलिङ्गः अपि अव्ययं नीलालकमध्यशोभी नीलाश्च ते अलकाः नीलालकाः नीलालकानां मध्ये शोभते इति तथोक्तं नीलालकमध्यशोभि नाम कर्णिकारस्य विशेषणम् अतः नीलालकमध्यशोभि शोभिनी शोभीनि शोभि शोभिनी शोभीनि इति शब्दः प्रथमा विभक्ति एकवचनान्तः नीलालकमध्यशोभि शोभिनी शब्दः नपुंसकलिंगः प्रथमा विभक्ति एकवचनं विस्रंसयन्ती वि उपसर्गपूर्वक स्रंस धातु निच् तदनन्तरं शत्रु अनन्तरं ङीप् एवं विस्रंसयन्ती विस्रंसयन्त्यौ विस्रंसयन्त्यः नदी नद्यौ नद्यः इव विस्रंसयन्ती इति ईकारान्त स्त्रीलिङ्गः प्रथमा विभक्ति एकवचनान्तः नवं च तत् कर्णिकारं नवकर्णिकारं पुष्पम् अतः नवकर्णिकारं नवकर्णिकारे नवकर्णिकारी नव इदानीं विस्रंसयन्ती इति सकर्मकधातुः स्रंसधातुः अतः निजन्ते अतः नवकर्णिकारम् इति द्वितीया विभक्ति एकवचनं चकार कृ धातुः लिट् कृ धातोः कर्तरि परस्मैपदी लटी लिटि लिटि प्रथमपुरुष एकवचनं चकार चक्रतुः चक्रुः नव कर्णच्युतपल्लवेन कर्णात् च्युतं कर्णच्युतं कर्णच्युतं च तत् पल्लवं कर्णच्युतेन पल्लवेन कर्णात् च्युतः पल्लवः यस्य कर्णात् च्युतः पल्लवः यस्य कर्णच्युतपल्लवः तेन कर्णच्युतपल्लवेन मूर्धना इत्यस्य विशेषणम् अतः कर्णच्युतपल्लवेन कर्णच्युतपल्लव मूर्धन्य शब्दः पुल्लिङ्गः खलु मूर्धा मूर्धानु मूर्धन अतः कर्णच्युतपल्लव शब्दः अपि पुल्लिङ्गः एव विशेषणत्वात् अपो कर्णच्युतपल्लवः कर्णच्युतपल्लवौ कर्णच्युतपल्लवः पल्लवेन इति रामेण इतिवत् कर्णच्युतपल्लवेन इति तृतीया भक्ति एकवचनं मूर्धना मूर्धन् शब्दः नकारान्तः मूर्धा मूर्धानो मूर्धानः मूर्धना मूर्धभ्यां मूर्धभिः इति तृतीया भक्ति एकवचनं प्रणामः प्रणामः नमस्कारः प्रणामं नमस्कारं द्वितीया भक्ति एकवचनं वृषभध्वजाय वृषभः ध्वजः ध्वजे यस्य सः वृषभध्वजः तस्मै वृषभध्वजाय रामाय उमा अपि नीलालकमध्यशोभि नीलालकानां मध्ये शोभते इति तथोक्तम् अलकन्यस्तम् अलकः नाम पुरतः विद्यमानः केशविशेषः तत्र न्यस्तं तत्र स्थापितम् इत्यर्थः नवकर्णिकारं पुष्पं विस्रंसयन्ती एवमेव कर्णच्युतपल्लवेन कर्णात् च्युतः पल्लवः यस्य तेन कर्णच्युतपल्लवेन मूर्धना मस्तकेन वृषभध्वजाय परमेश्वराय प्रणामं नमस्कारं चकार अकरोत् क्रियाग्रहणाति संप्रदानत्वं वृषभध्वजाय प्रणामम् अकरोत् उमा made a bow to the bull emblemed god with her head when the tender leaf on the ear dropped down and a fresh karnikara flower shining in the midst of her black tresses got loosened तथा पार्वती नमस्कारं कृतवती अनन्यभाजं पतिमा पुनहीति सा तथ्यमेवाभिहिता भवेन न हीश्वरव्याहृतयः कदाचित् पुष्णन्ति लोके विपरीतमर्थम् अनन्यभाजं पतिमा पुनहीति सा तथ्यमेवाभिहिता भवेन न हीश्वरव्याहृतयः कदाचित् पुष्णन्ति लोके विपरीतमर्थम् अनन्यभाजं पतिम् आप्नुहि इति सा तथ्यम् एव अभिहिता भवेन न हि ईश्वरव्याहृतयः कदाचित् पुष्णन्ति लोके विपरीतम् अर्थम्
इति पदच्छेदः। सा पार्वती भवेन परमेश्वरेण अनन्यभाजं पतिमाप्नुहि इति आशीर्वादरूपेण तथ्यं सत्यमेव अभिहिता उक्ता। सा पार्वती परमेश्वरेण अभिहिता। किमिति अभिहिता, किमिति उक्ता? अनन्यभाजं पतिमाप्नुहि इति उक्ता। तत् वचनं कीदृशम् आसीत्? तथ्यम् आसीत्। अतः तथ्यमेव सत्यतः एव सा पार्वती भवेन परमेश्वरेण अनन्यभाजं पतिम् आप्नुहि। अन्यां भजति इति अन्यभाग। வேறொரு மனைவியை கொள்ளாத ஒரு கணவன் உனக்கு கணவனாக அமையட்டும் என்று சா परमेश्वरेण अभिहिता। नाम भवत्याः तादृशः कश्चन पतिः भविष्यति यः अन्यां काञ्चिदपि स्त्रियं न अवलोकेत, मनसापि न चिन्तयेत्। यः तादृशः पतिः भवति अन्यां स्त्रियं मनसापि न चिन्तयति, तादृशः पतिः भवत्याः भवतु इति आशीर्वादं दत्तवान्। वस्तुतः पृष्ठतः सा एव परमेश्वरी तमेव परमेश्वरम् अङ्ग्यकरोत्, सः अपि एनाम् अङ्ग्यकरोत्। द्वयोर्मध्ये एव विवाहः। इदानीं परमेश्वरः पार्वतीम् एव अहं विवहिष्ये इति ज्ञातवान्। अतः तस्य मनसः आशीर्वादः आगच्छति, अनन्यभाजं पतिम् आप्नुहि। अन्यां स्त्रियं मनसापि यः न चिन्तयति तादृशः कश्चन पुरुषः भवत्याः पतिः भवतु इति आशीर्वादं। तत्तु सत्यमेव। यतः पृष्ठतः तदेव परमेश्वरस्य पार्वतीं विना अन्या कापि पत्नी नास्ति। गंगा इत्यादि वदन्ति जनाः, गंगा तु पत्नी नास्ति, नाम उपचारात् तथा वदन्ति नाम। परन्तु परमेश्वरः सर्वदा सोमः एव, सगंगः न भवति कदाचिदपि। गंगा सहितः, परन्तु पत्नीत्वेन नास्ति, सर्वदा मस्तके तां न्यस्तवान् तावदेव। अतः अनन्यभाजं पतिमाप्नुहि इति तथ्यमेव सा उक्ता। हि यतः ईश्वरव्याहृतयः, ईश्वरोक्ताः भगवता ईश्वरणे एव मुखतः व्याहृताः नाम ईरिताः शब्दाः कदाचिदपि क्वचिदपि लोके विपरीतमर्थं न पुष्णन्ति। तद्विपरीततया यस्मिन् अर्थे तेन उक्तं तस्मादर्थात् अन्यत्र गत्वा विपरीतमर्थं कदाचिदपि न पुष्णन्ति, न निवेदयन्ति। Those words coming out of the mouth of Parameshwara will never be mistaken. They will never go otherwise. Exactly the same intended meaning will fructify there in the action. अतः तस्य व्याहृतयः तस्य वचनानि कदाचिदपि विपरीतं मिथ्यारूपमर्थं न पुष्णन्ति, न निवेदयन्ति। भगवान् कदापि असत्यं न वदति। यतः सः परमेश्वरः भगवान् अस्ति, अतः अनन्यभाजं पतिमाप्नुहि इति तस्य आशीर्वादवचनं सर्वदा तथ्यमेव भवति इति श्लोकस्य अभिप्रायः। अनन्यभाजं नाम अन्यां भजति इति अन्यभाग, न अन्यभाग, अनन्यभाग तम अनन्यभाजम। अनन्यभाग, अनन्यभाजो, अनन्यभाजः, अनन्यभाजम, अनन्यभाजौ, अनन्यभाजः, अनन्यभाजा, अनन्यभाग्भ्याम, अनन्यभाग्भिः इत्येवं शब्दः भवति। अतः अनन्यभाग शब्दः जकारान्तः पुल्लिङ्गः द्वितीया विभक्ति एकवचनान्तः। पतिः इत्यस्य विशेषणं, अतः पुल्लिङ्गः अनन्यभाजं। पतिं, पतिः पति पतयः, पतिं पति पतीन्, पत्या पतिभ्यां पतिभिः, पत्ये पतिभ्यां पतिभ्यः, पत्युः पतिभ्यां पतिभ्यः, पत्युः पत्योः पतीनां, पत्यौ पत्योः पतिषु। पतिशब्दः समासे एव हरिशब्दवत् भवति, शुद्धे न तु भवति। अहं यथा उक्तवान् तथा भवति, स्मरन्तु।
अतः पतिम द्वितीया भक्ति एकवचनान्तः इकारान्तः पुल्लिङ्गः। आप्नुहि आप्नु व्याप्तौ इत्यस्मात् धातोः लोटि मध्यमपुरुषे एकवचनम् आप्नुहि। आप्नोतु आप्नुतात् आप्नुताम् आप्नुवन्तु। आप्नुहि आप्नुतात् आप्नुतम् आप्नुत। आप्नवानि आप्नवाव आप्नवाम इति रूपं। लोट् मध्यमपुरुषे आप्नु आप्नु व्याप्तौ इत्यस्मात् धातोः कर्तरि लोटि मध्यमपुरुषे एकवचनम् इति अव्ययम्। सा तेताः तां तेताः। तथ्यं सत्यम् इत्यर्थः नपुंसकलिङ्गम्। प्रथमा विभक्ति एकवचनम्। एव अव्ययम्। अभिहिता उक्ता इत्यर्थः अकारान्त स्त्रीलिङ्गः। प्रथमा विभक्ति एकवचनान्तः। भवेन रामेण तृतीया भवशब्दः अकारान्तः पुल्लिङ्गः तृतीया विभक्ति एकवचनान्तः। न अव्ययं हि अव्ययम् ईश्वरस्य व्याहृतयः ईश्वरव्याहृतयः। ईश्वरव्याहृतिः व्याहृतिः व्याहृतयः न वा? व्याहृतिं व्याहृतिः व्याहृतिः व्याहृत्या व्याहृत्य एवं इकारान्त स्त्रीलिङ्गः प्रथमा विभक्ति बहुवचनान्तः। कदाचित् अव्ययम्। पुष्णन्ति पुष्णाति पुष्णीतः पुष्णन्ति। पुष्णासि पुष्णीतः पुष्णीथ। पुष्णामि पुष्णीवः पुष्णीमः। पुष धातुः तस्य प्रथमपुरुष बहुवचनं। लोके सप्तम एकवचनं लोकशब्दस्य। विपरीतं विपरीतं विपरीते विपरीतानि अर्थम् इत्यस्य विशेषणम् अतः द्वितीया भक्ति एकवचनं। विपरीतः अर्थः विपरीतम् अर्थम्। अतः विपरीत शब्दस्य अकारान्त पुल्लिङ्गस्य द्वितीया विभक्ति एकवचनम्। अर्थशब्दः इति अकारान्त पुल्लिङ्गस्य द्वितीया विभक्ति एकवचनम्। सा कृतप्रणामा कृतनमस्कारा सा देवी भवेन नाम हरेण परमेश्वरेण अन्यां न भजति तम् अनन्यभाजं भजोन्विः इति न्विप्रत्ययः तत्र प्रयुक्तः अस्ति। सर्वनाम्नो वृत्तिमात्रे पूर्वपदस्य पुंवत् भावः इति अनन्यभाजं न वा? अन्याम् इति स्त्रीलिङ्गः खलु, परन्तु समासे अन्यभाग इत्येव भवति। अतः सर्वनामशब्दानाम् अन्यशब्दः सर्वनामशब्दः। अतः तस्य यदा वृत्तिः उच्यते तस्मिन् वृत्तिमात्रे पूर्वपदस्य अन्य इत्यस्य पुंवत् भावः, अतः एव स्त्रीत्वस्य आकारस्य इत्यादेः लोपः भवति पूर्वद्भावात्। अतः अनन्यभाजं पतिम् आप्नुहि इति तथ्यं सत्यमेव अभिहिता उक्ता। उत्तरत्र तथैव संभवात्। पश्चात् पंचमे सर्गे परमेश्वर पार्वत्योः विवाहः भविष्यति। वयम् इदानीं तृतीये सर्गे स्मः न वा? अभिदधातेः ब्रुवर्थस्य दुहादित्वात् अप्रधाने कर्मणि क्तः। तत्र अभिदधाति इत्यस्य वदति ब्रवीति इत्यर्थः। अतः ब्रुवर्थस्य नाम ब्रूधातोः यः अर्थः स एव अर्थः अभिदधातेः अभि उपसर्गपूर्वक धा धातोः अपि भवति इत्यस्मात् तत्र दुहादित्वात् दुह्याच् दन् रुधि प्रच्छचि ब्रूषा सुजिमत् मुषां कर्मयुक्स्या दकथितं तथा स्यान् निहृकृष्वहाम् इति वयम् उत्तरत्र पठिष्यामः। कुत्र कारक प्रकरणे व्याकरणे तत्र दुहादि भवति। तत्र गौणे कर्मणे दुह्यादेः प्रधाने निहृकृष्वहाम् इत्यस्ति भाष्यवचनम्। अतः अप्रधाने कर्मणि क्तः प्रत्ययः भवति। तथा हि ईश्वरव्याहृतयः ईश्वरस्य महापुरुषोक्तयः कदाचिदपि लोके भुवने लोकस्तु भुवने जने इत्यपरः। विपरीतं नाम विसंवादिनं மாறுபடி வேறு மாறியாக முன்பு ஒரு மாதிரி சொன்னோம் பின்பு வேறு மாதிரி மாறுகிறது. ஸோ நோ அப்சல்யூட்லி சேஞ்ச் ஆஃப் அர்த்தம். विपरीतं विसंवादिनम् अर्थम् अभिधेयं न पुष्णन्ति न बोधयन्ति. Their words never go astray. She was indeed told the truth by Bhava, that is Parameshwara, when he said, let you get a husband who will not attend to any other woman. The words of the mighty don't foster essence contrary to their meaning in this world, because they are too great a people that their word cannot go contrary to the intended meaning of the user. कामस्तु बाणावसरं प्रतीक्ष्य पतंगवद्वह्निमुखं विविक्षुः उमा समक्षं हरबद्धलक्ष्यः शरासनज्यां मुहुराममर्ष. कामस्तु बाणावसरं प्रतीक्ष्य
पतंगवत् वह्निमुखं विविक्षुः उमा समक्षं हरबद्धलक्ष्यः शरासनज्यां मुहुराममर्श कामः तु बाणावसरं प्रतीक्ष्य पतंगवत् वह्निमुखं विविक्षुः उमा समक्षं हरबद्धलक्ष्यः शरासनज्यां मुहुः आममर्श इति पदच्छेदः। कामस्तु कामः तु पतंगवत् वह्निमुखं विविक्षुः बाणावसरं प्रतीक्ष्य उमासमक्षं हरबद्धलक्ष्यः सन् शरासनज्यां मुहुः आममर्श। कः अर्थः? कामः मन्मथः तु पतंगः वह्निमुखं यथा तथा प्रवेष्टुम् इच्छन्। पतंगः नाम विटिल् पूची न वा? पतंगः नाम कश्चन कीटविशेषः यः रात्रौ यदा सूर्यास्तमनं जायते कुत्रचित् यदा दीपः भवति दीपोन्मुखं गच्छति न वा? तादृशः पतंगः विट्टिल् पूची इति तमिळ् मध्ये वयं कथयामः। तादृशः जन्तुः यदा प्रकाशः भवति दीपः भवति दीपोन्मुखम् आगच्छति दीपे एव पतति दीपेन एव दग्धो भवति भस्म भवति। तस्य तु तथा अस्ति। पतंग पक्षिणः पतंग इति कीटविशेषः सः सर्वदा डयते। डयमानः सः यत्र यत्र वह्निः अस्ति तत्र तत्र वह्निमुखमेव प्रविशति। रात्रौ वयं कार्यानं चालयामः चेत् अस्माकं कार्यानस्य हेड्लैट् भवति खलु तत् अभिमुखीकृत्य आगच्छन्ति पतंगाः। यत्र यत्र प्रकाशः भवति प्रकाशोन्मुखम् आगच्छन्ति ते पतंगाः पतन् गच्छन्ति इति पतंगाः कीटविशेषः। पतंगः यथा वह्निमुखं वह्निः यत्र अस्ति तत्र आगत्य तत्रैव वह्नौ पतति तथैव अयमपि मन्मथः पतंगवत् वह्निमुखं विविक्षुः वह्नेः आहाररूपेण भवितुं प्रयतमानः न वा? बाणावसरं प्रतीक्ष्य कदा कस्मिन् क्षणे अहं मम बाणं प्रयुञ्जे इति तत्र प्रतीक्ष्य कालावसरं प्रतीक्ष्य उमा समक्षम उमायाः पुरतः हरबद्धलक्ष्यः सन् हरे परमेश्वरे लक्ष्यं बद्ध्वा स्वस्य लक्ष्यं परमेश्वरः एवमेव पश्यति। एवं हरबद्धलक्ष्यः सन् हरे स्वस्य लक्ष्यं बद्ध्वा शरासनज्यां शरस्य आसनम् अस्ति कुत्र शरः बाणः तेषाम् उपवेशनस्थानं किमस्ति ज्या स्ट्रिङ्ग् एव तत्र ज्यां शरासनज्यां तत्र स्ट्रिङ्ग् पुनः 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 आममर्श सम्यक् सः परामृष्टवान्। पश्यन्तु क्रिकेट् मध्ये अपि यदा बौलर् भवति बैट्स्मन् रेडी भवति तदा सः किं करोति बैट् पुनः पुनः भूमौ टक् टक् करोति नाम ऐ एम् प्रिपेर्ड् टु फेस् द बाल् नो एवमेव न तिष्ठति। यदा तिष्ठति तदा स्वस्य प्रिपेर्ड्नेस् सूचयति। कथं सूचयति? ठक् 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 इति भूमौ ताडयति बैट् द्वारा नाम एवमेव अयमपि मन्मथः यदा परमेश्वरमेव लक्ष्यं बद्ध्वा उमा समक्षम् उमायाः पुरतः यदा परमेश्वरः भवति परस्परं द्वयोः मुखस्य सामीप्यं यदा भवति परस्परं यदा 2 फीट् मध्ये दर्शनं भवति तदा एव अहं मम बाणं प्रयुञ्जीय इति चिन्तयन् शरासनज्यां नाम ऐ एम् प्रिपेर्ड् अडि पट् यदा क्षणं भवति तस्मिन् क्षणे एव वितौट् वेस्टिङ्ग् ईवन् सिङ्गल् सेकेण्ड् I would be capable of releasing my bow at the target. नाम तथा सः मुहुर्मुहुः पुनः पुनः आममर्श शरासनज्यां पुनः पुनः सः परामृष्टवान्। कामः रामः तु अव्ययम् बाणस्य अवसरः नाम बाणाय अवसरः अथवा बाणस्य अवसरः नाम अवसरः नाम सन्दर्भः बाणाय अवसरः नाम बाणप्रयोगाय अवसरः बाणावसरः तं बाणावसरं रामं प्रतीक्ष्य प्रति उपसर्गपूर्वक ईक्षधातोः ल्यपु प्रत्ययान्तम् अव्ययम् पतंगवत् पतंगः इव इवार्थे वतिः तेन तुल्यं क्रिया चेत् वतिः इति वति प्रत्ययः अस्ति अतः पतंगवत् नाम पतंग इव पतंगवत् पतंगवती पतंगवन्ति पतंगवत् इति अव्ययम् वह्निमुखं वह्नेः मुखं वह्निमुखं द्वितीया भक्ति एकवचनं वह्निमुखं वह्निमुखे वह्निमुखानि विविक्षुः वेष्टुम् इच्छा विवीक्षा नाम प्रवेष्टुं
नाम नुळैवदर्कु टु एंटर अत्र इच्छा अस्ति नास्ति तम सिद्धः अस्ति इत्यर्थः विविक्षु नाम प्रवेष्टुं सिद्धः सन् इत्यर्थः अत्र सन् प्रत्ययस्य अतः विविक्षुः सिद्धः सन् विविक्षुः विविक्षुः विवक्षवः गुरुः गुरु गुरवः इव विविक्षुः विविक्षुः विवक्षवः प्रथमा विभक्ति एकवचनान्तः उमायाः समक्षम् अक्ष्णः समीपं समक्षम् उमायाः समक्षम् उमा समक्षम् अत्रापि प्रथमा विभक्ति एकवचनान्तः हरबद्धलक्ष्यः हरे बद्धं हरे बद्धं लक्ष्यं येन सः हरबद्धलक्ष्यः तथाविधः सन् हरबद्धलक्ष्यः इति रामः हरे बद्धं लक्ष्यं यस्य हरे बद्धं लक्ष्यं येन क्षम्यतां हरे बद्धं लक्ष्यं येन सः हरबद्धलक्ष्यः रामः शरासनस्य शरस्य आसनं शरासनं शरासनस्य ज्या शरासनज्या तां शरासनज्यां मुहुः अव्ययम् आममर्ष आ उपसर्गपूर्वक मृष धातोः लिटि ममर्ष ममर्षतुः ममर्षुः प्रथमपुरुष एकवचनम् कामस्तु बाणावसरं प्रतीक्ष्य बाणप्रयोगसन्दर्भं प्रतीक्ष्य उमासन्निधानात् अयमेव बाणप्रयोगसमयः इति ज्ञात्वा यदा पार्वती समीपम् आगतवती नौ इट इज द टाइम फॉर मी टू हिट माय टार्गेट इति ज्ञात्वा पतंगेन तुल्यं पतंगवती शलभवत् या विट्टिल पूची शलभः समौ पतंग शलभौ इत्यपरः तेन तुल्यं क्रिया चेत् द्वितिः इति वदि प्रत्ययः वह्निमुखं विविक्षुः प्रवेष्टुम् इच्छुः विशतेः सन्नन्तत्वात् ऊ प्रत्ययः विविक्षु इति उमायाः समक्षम् अक्ष्णः समीपम् उमा समक्षम् अव्ययीभावे शरत् प्रभृतिभ्यः इति समासान्तः अच् प्रत्ययः इदा अक्षि शब्दः इकारान्तः खलु अतः तस्य अकारान्तत्वं येन अच् प्रत्ययः समासान्तः अव्ययीभावे शरत् प्रभृतिभ्यः इति सूत्रेण अतः हरसमक्षः हरबद्धलक्ष्यः हरे बद्धलक्ष्यः सन् शरासनस्य ज्यां मौर्वी मुहुर्मुहुः आममर्ष परामृष्टवान् काम having seized this as the proper opportunity for discharging his arrow being as if desirous of entering the fire like moth touched again and again the string of his bow having fixed his eye on Hara as his target while Uma stood hard by literally in the presence of Uma. अथोपनिन्ये गिरिशाय गौरी तपस्विनी ताम्र रुचाकरेण विशोषितां भानुमतो मयूखैः मंदाकिनी पुष्कर बीजमालाम् अथ उपनिन्ये गिरिशाय गौरी तपस्विने ताम्र रुचाकरेण विशोषितां भानुमतः मयूखैः मंदाकिनी पुष्कर बीजमालाम् इति पदच्छेदः अथ गौरी नाम गौरी नाम श्वेतवर्णा इत्यर्थः नाम पर्वतराजः हिमवान् हिमवान् हिमः सर्वदा श्वेतवर्णः भवति गौरवर्णः भवति अतः गौरवर्णस्य हिमवतः पुत्री इयम् अपि गौरी एव भवति न श्वेतवर्णा एव अथ गौरी तपस्विने गिरिशाय तपस्वी यः भवति गिरिशः नाम गिरीशो मृडः इति अमरकोशः नाम गिरिशेते इति गिरिशः कैलास शिखरे रम्ये शंकरस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मन शिवसंकल्पमस्तु इति वयं महान्यासपाठे कुर्मः अतः गिरिशः नाम गिरिशेते अस्ति इत्यर्थः गिरिशाय परमेश्वराय ताम्ररुचाकरेण ताम्रवत् अरुणवर्णेन
करेण हस्तेन भानुमतः मयूखैः भानुमतः सूर्यस्य भानुः नाम किरणानि किरणवान् सूर्यः तस्य सूर्यस्य मयूखैः किरणैः विशोषितां सम्यक् शुष्कीकृतां मन्दाकिनी पुष्करबीजमालां मन्दाकिनी वियद्गङ्गा नाम मन्दाकिनी नाम गङ्गा गङ्गायाः पुष्करं नाम तामरैपू लोटस् नाम पद्मपुष्पं मन्दाकिन्यां जातं पुष्करं मन्दाकिनी पुष्करं नाम मन्दाकिनी गङ्गायां जातं पङ्कजपुष्पं तस्य बीजं अदुल ओरु मणि इरुक्कुम तेन मणिना एव माला निर्मीयते अप्पो तामरमणि मालै इत्यर्थः लोटस सीड्स टुगेदर मेक अ माला मेकिंग अ गार्लैंड using lotus seeds नाम मंदाकिनी पुष्कर बीजमालां उपनिन्ये परमेश्वराय सा उपायन रूपेण दत्तवती निवेदितवती गौरी अपि नमस्कारं कृत्वा किं कृतवती हस्ते एकां मंदाकिनी पुष्कर बीजमालाम् आनीतवती परमेश्वराय अर्पयितुम् अतः तां मालां परमेश्वराय सा दत्तवती अथ अव्ययम् उपनिन्ये उप इत्युपसर्गपूर्वक नय धातोः निन्ये कर्मणि लिटि निन्ये निन्याते निन्नीरे इति प्रथमपुरुषे एकवचनं गिरीशाय गिरीशः गिरीशः नाम गिरीशः नाम गिरीणां ईशः अत्र तु गिरिशः ह्रस्वः तर्हि गिरिशेते इति गिरिशः नाम अतः गिरीशाय रामाय गौरी गौर्यौ गौर्यः तपस्विने तपः अस्य अस्ति इति तपस्वी नाम अतः तपस्विन् शब्दः तपस्वी तपस्विनौ तपस्विनः तपस्विन् तपस्विने तपस्विभ्यां तपस्विभ्यः चतुर्थी एकवचनम् अतः तपस्विन् शब्दस्य नकारान्तस्य पुल्लिङ्गस्य चतुर्थी एकवचनं ताम्ररुचा ताम्रवत् रोचते शोभते इति ताम्ररुक् तेन ताम्ररुचा करेण इत्यस्य विशेषणम् अपो ताम्ररुक् ताम्ररुचौ ताम्ररुचः ताम्ररुचौ ताम्ररुचं ताम्ररुचौ ताम्ररुचः ताम्ररुचा इति ताम्ररुक् शब्दस्य तृतीया विभक्ति एकवचनं करेण इत्यस्य विशेषणम् अतः पुल्लिङ्गः करेण रामेण विशोषितां विशेषेण शोषितां विशोषितां सम्यक् शोषिताम् इति अर्थः नन्ना काय वச்சாச்சு ஈரமாக இருக்கும் மாலை நம்ம அதோடைய மணி அதெல்லாம் எடுத்து நல்லா காய வச்சாச்சுன்னா நல்லா சுருங்கிடும் அப்புறம் அதில் நல்லா ஓட்டை போட்டு யூ ஹாவ் டு கிரியேட் அ ஹோல் அண்ட் கிரியேட் அ மாலா அவுட் ஆஃப் ஆல் தீஸ் तामरै लोटस सीड्स नाम अतः सम्यक् विशोषितां सम्यक् सूर्य आतपे विशोषितां भानुमतः मयूखैः सूर्यस्य किरणैः विशोषितां मन्दाकिनी पुष्करबीजमालां भानुमतः विशोषिताम् आकारान्त स्त्रीलिङ्गः द्वितीय एकवचनान्तः भानुमान् भानुमन्तौ भानुमन्तः भानुमत् शब्दः तकारान्तः पुल्लिङ्गः षष्ठी एकवचनान्तः भानुमतः भानुमतोः भानुमतां मयूखः मयूखैः तृतीया भक्ति बहुवचनं मन्दाकिनी पुष्करबीजमालां मन्दाकिन्याः पुष्कराणि मन्दाकिनी पुष्कराणि नाम पद्मानि इत्यर्थः मन्दाकिनी पुष्कराणां बीजानि मन्दाकिनी पुष्करबीजानि मन्दाकिनी पुष्करबीजैः निर्मिता माला मन्दाकिनी पुष्करबीजमाला तां मन्दाकिनी पुष्करबीजमालां माला शब्दः आकारान्त स्त्रीलिङ्गः द्वितीया भक्ति एकवचनान्तः अथ गौरी तपः अस्य अस्ति इति तपस्वी अस्माया मेधा सृजो विनिः इति विनि प्रत्ययः तस्मै तपस्विने गिरिशाय ताम्ररुचा रक्तवर्णेन सिवந்த கரங்களால் करेण भानुमतः अंशुमतः सूर्यस्य मयूखैः किरणैः विशोषितां सम्यक् शोषतां नीतां मन्दाकिनी पुष्करबीजमालां मन्दाकिन्याः गङ्गायाः पुष्कराणि पद्मानि तेषां बीजानि तेषाम् अथवा तैः निर्मितां मालां जपमालिकाम् उपनिन्ये समर्पितवती शी ऑफर्ड द गौरी देन गौरी ऑफर्ड टू गिरीशा given to asceticism a rosary of the seeds of lotuses grown in the mandakini that is Ganga and dried up by the rays of the sun
வித் ஹேண்ட் ஆஃப் ரோசி கலர். தாமிரமணியும் சிகப்பாக இருக்கும், இவ கையும் சிவப்பாக இருக்குது, கொடுத்து கொடுத்து சிவந்த கைகள். நான் என்னையே நான் கொடுக்குறேன் உனக்கு பரமேஸ்வரா இति सा एवं सिम्बालिकली परमेश्वराय निवेदयति. अव प्रतिगृहीतुं प्रणयिप्रियत्वात् त्रिलोचनस्तामुपचक्रमे च सम्मोहनं नाम च पुष्पधन्वा धनुष्यमोघं समधत्तबाणं. प्रतिगृहीतुं प्रणयिप्रियत्वात् त्रिलोचनस्तामुपचक्रमे च सम्मोहनं नाम च पुष्पधन्वा धनुष्यमोघं समधत्तबाणं. प्रतिगृहीतुं प्रणयिप्रियत्वात् त्रिलोचनः ताम् उपचक्रमे च सम्मोहनं नाम च पुष्पधन्वा धनुषी अमोघं बाणं नाम समधत्त बाणं. प्रतिगृहीतुं प्रणयिप्रियत्वात् त्रिलोचनः ताम् उपचक्रमे च सम्मोहनं नाम च पुष्पधन्वा धनुषी अमोघं समधत्त बाणम् इति पदच्छेदः. अन्वयः कथं? त्रिलोचनः परमेश्वरः च सोऽपि सा मंदाकिनी पुष्कर बीजमालाम् अर्पितवती. परमेश्वरः किं करोति? परमेश्वरः अपि सोऽपि he has to reciprocate. त्रिलोचनः च परमेश्वरः अपि प्रणयिप्रियत्वात् स्वस्मिन् ये ये भक्तिं कुर्वन्ति तेषां विषये सः अत्यन्तं प्रियः भवति. अतएव तस्य आशुतोषः इति नाम. ஏகபில்வம் சிவார்ப்பணம். ஒரே ஒரு பில்வத்தை தலை வச்சா கூட குளித்து போடுவார். பால் தேனு किमपि न आवश्यकं, केवलं जलं स्थापयितुं मस्तके तस्य सन्तोषः. अत एव वयं शिवालयेषु धारापात्रम् इति कृत्वा ततः जलं टक् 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 इति रूपेण बिन्दुशः स्रवति, बिन्दुशः पतति. तेन परमेश्वरः तृप्तः भवति. शिवरात्रिदिने माघमासे कृष्णत्रयोदशी चतुर्दश्यां महाशिवरात्रि दिने चतुर्वारमपि वयं रात्रौ अभिषेकम् अर्चनम् इत्यादि कुर्मः. सः सन्तोषेण स्वीकरोति. अतः प्रणयिप्रियत्वात् ये भक्ताः भवन्ति तेषां भक्तिं सम्यक् गृहीत्वा तेषाम् अत्यन्तं प्रियः भवति तेषां विषये. अतः प्रणयिप्रियत्वात् भक्तेषु अत्यन्तं प्रियवत्वात् तां मालां मंदाकिनी पुष्कर बीज माला या दत्ता तां मालां प्रतिगृहीतुं स्वीकर्तुम् उपचक्रमे प्रयत्नं कृतवान्. He also came forward to receive the gift offered by Parvati in the form of pushkara bija mala. पुष्पधन्वा च. नौ पुष्पधन्वा मन्मथः यः तत्र सन्दर्भं पश्यन् भवति सः सम्मोहनं नाम अस्त्रं. तस्य सम्मोहनं नाम उन्मादः तापनः शोषणः स्तम्भनः इति तस्य मन्मथस्य यथेष्टं बाणाः भवन्ति. तत्र सम्मोहनं नाम जनान् मोहयति. ஒண்ணுமே தெரியாது அப்படியே ஆன் இருப்பாரு. People will never realize where they are, what they do once they are hit by this सम्मोहनम्. अतः तादृशं सम्मोहनं नाम अमोघं कदापि व्यर्थं न भवति, सर्वदा सक्सेसफुल एव भवति. सर्वदा विजयसम्पादकं बाणं सम्मोहनं नाम बाणं धनुषी स्वस्य चापे समधत्त सः सम्यक् स्थापितवान्. प्रतिगृहीतुं प्रतिग्रहणं नाम स्वीकरणं. प्रति उपसर्गपूर्वक ग्रह उपादाने धातोः तुमुन् प्रत्ययान्तम् अव्ययम्. प्रणयिप्रियत्वात् प्रणयिषु प्रियः प्रणयिप्रियः तत्त्वं प्रणयिप्रियत्वं तस्मात् प्रणयिप्रियत्वात् प्रणयिप्रियत्वं प्रणयिप्रियत्वे प्रणयिप्रियत्वानि. पंचमी विभक्ति एकवचनं. त्रिलोचनः त्रीणि लोचनानि यस्य सः त्रिलोचनः. प्रथमा विभक्ति एकवचनं. तां मालाम् इत्यस्य विशेषणम्. अतः स्त्रीलिङ्गं सा तेताः तां तेताः. द्वितीया भक्ति एकवचनम्. उपचक्रमे उपसर्गपूर्वक क्रमु पादविक्षेपे इत्यस्मात् धातोः लिटि नाम आत्मनेपदी लिटि प्रथम पुरुष एकवचनं. चक्रमे चक्रमाते चक्रमिरे
इति रूपं च अव्ययं सम्मोहनं सम्मोहने सम्मोहनानि द्वितीया भक्ति एकवचनं नाम नाम नाम्नि नामनि नामानि नामन् शब्दः नकारान्तः नपुंसकलिङ्गः प्रथमा विभक्ति एकवचनान्तः च अव्ययं पुष्पधन्वा पुष्पं धनुः यस्य सः पुष्पधनुः पुष्पधन्वा तस्य अनङ् इति प्रत्ययः भवति पुष्पधन्वन् इति भवति अपो पुष्पधन्वा पुष्पधन्वानो पुष्पधन्वानः इति रूपं भवति अतः पुष्पधन्वा इति अनङ् विशिष्टः शब्दः धन्वन् नकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनान्तः धनुषी धनुः धनुषी धनुषी धनुः धनुषी धनुषी धनुषा धनुर्भ्यां धनुषः धनुषोः धनुषां धनुषी इति धनुशब्दस्य सकारान्तस्य नपुंसकलिङ्गस्य सप्तमी विभक्ति एकवचनम् अमोघं बाणस्य विशेषणम् अतः पुल्लिङ्गः अमोघः न मोघः अमोघः तम् अमोघं रामं समधत्त सम उपसर्गपूर्वक डुधाञ् धारणपोषणयोः इत्यस्मात् धातोः अधत्त एवं लङ् लकारः अधत्त प्रथमपुरुषे एकवचनं बाणं बाणः बाणौ बाणः बाणं बाणौ बाणान् द्वितीया भक्ति एकवचनान्तः सम उपसर्गपूर्वक डुधाञ् धारणपोषणयोः इत्यस्मात् आत्मनेपद धातोः कर्तरी लङि रूपं समधत्त ओके प्रतिगृहीतुम् इति त्रिलोचनः च प्रणयिप्रियत्वात् अर्थिप्रियत्वात् ये अर्थयन्ते नाम प्रार्थयन्ते तेषु प्रियः वा अर्थिप्रियत्वात् भक्तप्रियत्वात् ताम् अक्षमालां प्रतिगृहीतुं स्वीकर्तुम् उपचक्रमे यत्नं कृतवान् पुष्पं धनुः यस्य सः पुष्पधन्वा कामः अपि वा संज्ञायाम् इति अनङादेशः यस् पुष्पधन्वन् सम्मोह्यते अनेन इति सम्मोहनं नाम नाम इति प्रसिद्धम् अमोघं बाणं सायकं धनुषी समधत्त संहितवान् इदिल पूट्टिनान् अंबै पूट्टिनान् इत्यर्थः संहितवान् नाम योजितवान् kept the arrow on the string. The three-eyed God, through love for devotees, made ready to take the rosary. And the very moment the flower arrowed God placed on the bow his unfailing arrow called Sammohanam. Placed on the bow. Which part of the bow? String of the bow. His unfailing arrow called Sammohana. Right? हरस्तु किंचित परिलुप्त धैर्यः चंद्रोदयारंभ इवांबुराशिः उमामुखे बिंब फलाधरोष्ठे व्यापारयामास विलोचनानि हरस्तु किंचित परिलुप्त धैर्यः चंद्रोदयारंभ इवांबुराशिः उमामुखे बिंब फलाधरोष्ठे व्यापारयामास विलोचनानि हरः तु किंचित परिलुप्त धैर्यः चंद्रोदयारंभे इव अंबुराशिः उमामुखे बिंबफलाधरोष्ठे व्यापारयामास विलोचनानि इति पदच्छेदः हरः तु चंद्रोदयारंभे परमेश्वरस्तु चंद्रस्य उदय समये चंद्रस्तु रात्रौ मध्यरात्रौ मध्ये भवति तस्य तदा तस्य किरणानि अधिकतया भवन्ति परन्तु चन्द्रस्य उदयकाले तस्य किरणानि अत्यन्तं लघ्वीनि किरणानि भवन्ति सॉफ्ट किरणानि भवन्ति नॉट हाईली पेनेट्रेटिव किरणानि भवन्ति तस्य तथा अंबुराशिः समुद्रः इव किञ्चित् परिलुप्तधैर्यः नाम चन्द्रोदयस्य आरम्भकाले समुद्रे तरङ्गः अत्यन्तं न्यूनः भवति यदा 7, 8, 9 o'clock, 10 o'clock, 11 o'clock, 12 o'clock भवति तदा तत्र तरङ्गाः पौर्णम्याम् अत्यधिकतया भवन्ति परन्तु आरम्भकाले चन्द्रो उदयकाले तावत् अधिकं तरङ्गाः न भवन्ति अतः चन्द्रोदयकाले एव अंबुराशौ नाम समुद्रे किञ्चिदिव चलनं भवति एवमेव
चंद्रस्य उदयकाले समुद्रः यथा किंचिदिव डिस्टर्ब्ड भवति तथैव किंचित् परिलुप्तधैर्यः। इतः पूर्वं सः अत्यन्तं ब्रह्मचर्यव्रतं नैष्ठिकब्रह्मचर्यव्रतं धृत्वा तपः कृतवान्। इदानीं तद्धैर्यं किंचिदिव परिलुप्तं। ही लॉस्ट अ बिट ऑफ हिज धृति धैर्यं of maintaining his celibacy. Now slowly he lost a bit of his celibacy vrata. nama parilupta dhairya sanne bimba phaladharoष्ठे uma mukhe bimba phalam kovai palam pondra udagalai konda bimba phalam nama bimbi रक्त कलर भवति तस्य अन्तः। अतः बिम्बफलं यथा भवति तथा विद्यमाने अधरोष्ठे अधा विद्यमाने अधरोष्ठे तद्वति उमामुखे बिम्ब கோவை பழம் போன்ற பழங்களை கோவை பழம் போன்ற உதடுகளை கொண்ட உமாவினுடைய முகத்தில் उमायाः मुखे सः विलोचनानि विशिष्टानि इमानि त्रीणि लोचनानि अपि व्यापारयामास। एवं दृष्टवान्। कण्णु नरके இந்த பொண்ணுக்கு மூக்கு கூட நல்லா இருக்கே, உதடு இவ்வளோ அழகாக இருக்கேப்பா इत्येवं सः परिलुप्त धैर्यः। यतः सः धैर्यं परिलुप्तवान् अतः एव तस्याः उदड् नाम ओष्ठे विलोचनानि व्यापारयामास। अतः एतेन परमेश्वरस्य रतिभावः अभिव्यक्तः भवति। नौ परमेश्वर इस् स्लोलि टु somewhat not iti but somewhat he also lost himself towards uma ityartha idena abhivyajyate. avarum kaadal valayil vilundu vittar avladhaan yara irundane enna atah haraha iti haraha ramah tu अव्ययम किंचित अव्ययम परिलुप्त धैर्यः परिलुप्तः परिलुप्तं धैर्यं येन प्रणयेषु परिलुप्तं नाम सत्यं परिलुप्तं धैर्यं यस्य सः परिलुप्त धैर्यः रामः। चंद्रोदयारंभः चंद्रस्य उदयः चंद्रोदयः चंद्रोदयस्य आरंभः चंद्रोदयारंभः तस्मिन् चंद्रोदयारंभे इति सप्तम एकवचनम्। इव अव्ययम् अंबुनां राशिः अंबुराशिः अंबुराशिः इति इकारान्तः पुल्लिङ्गः प्रथमाविभक्ति एकवचनान्तः। उमा मुखे उमायाः मुखम् उमामुखं तस्मिन् उमामुखे बिम्बफलाधरोष्ठे बिम्बफलतुल्यः अधरोष्ठः यस्य बिम्बफलाधरोष्ठः तस्मिन् बिम्बफलाधरोष्ठे उमामुखस्य विशेषणम्। अतः उमामुखे इति तस्य विशेष्यं सप्तम्याम् अस्ति। उमामुखे उमायाः मुखम् उमामुखं तस्मिन् उमामुखे बिम्बफलाधरोष्ठे व्यापारयामास। वि आ उपसर्गपूर्वक पारधातोः लिटि रूपं व्यापारयामास पारयति पारयामास लिड् रूपं प्रथमपुरुषे एकवचनं। विलोचनानि विशिष्टानि च तानि लोचनानि विलोचनानि प्रथमा विभक्ति बहुवचनं सारी द्वितीया विभक्ति बहुवचनं। विलोचनानि व्यापारयामास सत्यं द्वितीया विभक्ति बहुवचनं। हरस्तु किंचित् परिलुप्तधैर्यः न वा। हरः इति हरस्तु हरोपि परमेश्वरापि चंद्रोदयारंभे अंबुराशिः यथा समुद्रः यथा तथा किंचित् ईशत् परिलुप्तधैर्यः न तु प्राकृतजनवत् नम्बल मारी उंगले इंगले मारी प्राकृतः जनाः तु अस्मादृशाः अत्यन्तं संसारिणः तद्वत् न किंचिदिव अत्यंत लुप्तधैर्यः इति न तु प्राकृतजनवत् अत्यन्त लुप्तधैर्यः किंचिदिव लुप्तधैर्यः एवं भाव इति भावः। बिम्बफलाधरोष्ठे बिम्बफलतुल्यः अधरोष्ठः यस्य तस्मिन् बिम्बफलाधरोष्ठे उमामुखे विलोचनानि नेत्राणि व्यापारयामास एवमेव सञ्चालितवान्। त्रिभिरपि लोचनैः
अस्माकं तु लोचनद्वयं चेत् परमेश्वरस्य त्रीणि लोचनानि अतः त्रिभिरपि लोचनैः साभिलाषं रोम्ब आसयोड अद्राक्षीत् दृष्टवान् इत्यर्थः एतेन भगवतो रतिभावोदयः उक्तः भगवान् परमेश्वरस्य रतिभावः शृङ्गाररसभावः उत्पन्नः भवति इति अभिव्यज्यते हर his firmness a little shaken as is the sea agitated at the rising of the moon, cast his eyes on Uma's face, the lower lip of which was like the bimba fruit. विवृण्वती शैलसुतापि भावम् अंगैः स्फुरद्बालकदम्बकल्पैः साचीकृता चारुतरेण तस्थौ मुखेन पर्यस्तविलोचनेन विवृण्वती शैलसुतापि भावम् अंगैः स्फुरद्बालकदम्बकल्पैः साचीकृता चारुतरेण तस्थौ मुखेन पर्यस्तविलोचनेन विवृण्वती शैलसुता अपि भावम् अंगैः स्फुरद्बालकदम्बकल्पैः साचीकृता चारुतरेण तस्थौ मुखेन पर्यस्तविलोचनेन शैलसुता शैलराजस्य सुता या पार्वती सा अपि परमेश्वरः तस्य परिलुप्तधैर्यः आसन् तस्याः बिम्बफलाधरोष्टे विलोचनानि व्यापारयामास அவ உதட பார்த்தார் இவ எப்படி சும்மா இருப்பாளா இவ்வளோ கிட்டக்க வந்து ஒரு ஆண் பார்த்தானா ஒரு பொம்னாட்டிக்கு எப்படி இருக்கும் அத்தः शैलसुता अपि சமானம் பாவம் அவருக்கு எப்படி ரொமான்ஸ் வந்திருக்கோ சேம் romantic ideas has struck Parvati also. She was also under the influence of Kama. Now, அவ்வளோ கிட்டக்கத்தில் ஒரு ஆள் இவ்வளோ அழகான ஆள் எவரை கல்யாணம் பண்ணிக்கணும்னு வந்து பண்ணிருக்க சுசுரூஷ பண்ணுறாளோ तादृशा कश्चन पतिः अत्र आगत्य समीपं तस्य ओष्ठं पश्यति चेत् ओ एतस्यापि मम विषये अभिप्रायः अस्ति इति ज्ञातवती पार्वती इदानीं हौ शी रेस्पाण्डेड् शैलसुतापि स्फुरद्बालकदम्बकल्पैः स्फुरति नाम सद्यः स्फुरति बालकदम्बकल्पैः अत्यन्तं कदम्बपुष्पाणि अत्यन्तं बालानि भवन्ति तद्वत् स्फुरन्ति नाम स्पार्क्लिंग इत्यर्थः स्फुरति नाम स्पार्क्लिंग बालकदम्ब टेंडर कदम्ब फ्लवर्स तद्वत् अंगैः शरीरैः नाम हारिपुलेशन् तस्याः जातम् इत्यर्थः तस्याः शरीरे मयूरकूच्चर्यर्द् इति तमिळ् मध्ये वदामः रोमहर्षः च जायते इति भगवान् अर्जुनः गीतायां वदति कृष्णं दृष्ट्वा विश्वरूपं दृष्ट्वा रोमहर्षः हारिपुलेशन् मुडिला टक्कुनु ஒரு ஷார்ப்பா வந்து நிக்கும் ஆச்சரியத்துல शैलसुतापि स्फुरद्बालकदम्बकल्पैः नाम विस्फूर्यमान बालकदम्ब पुष्प सहितैः अंगैः सर्वत्रापि शरीरे विद्यमानैः अंगैः भावं कामभावं शृङ्गारभावं विवृण्वती अभिव्यञ्जन्ती चारुतरेण अत्यन्तं सुन्दरेण पर्यस्तविलोचनेन नवा निवारितेन विलोचन परमेश्वर नेर पाकறதுக்கு தைரியம் இல்ல வெட்கம் तस्यातु लज्जा भवति अतः पर्यस्त विलोचनेन कण्ण அவரை பார்க்கறாருன்னு தெரியும் she knows that परमेश्वर looks at her but she doesn't want to look at him பார்த்து அசிங்கம் பார்க்கறாருன்னு தெரிஞ்சு மூஞ்சியை திருப்பிண்டா पर्यस्त विलोचनेन स्वस्याः लोचनद्वयमपि अन्यत्र लक्ष्यं कृत्वा तेन मुखेन साचीकृता एव मुखमपि किञ्चित् तिर्यक्कृत्वा तस्थौ नवा நீங்க வேணா பாருங்க ரவி வர்மா यदा चित्राणि रचयति तत्र हीरोइन या भवति सा एवं हीरो तत्र भवति चेत् उदाहरणार्थं दुष्यन्तः शकुन्तला तत्र पश्यतु चापि एवमेव तिष्ठति अत्र कटाक्षेण सह तं पश्यति परन्तु तं पश्यति इति न कोऽपि जानीयात् तथा भावभावं प्रेमभावं लज्जासहितं सः इदानीम् अभिव्यङ्क्ते इति साचीकृता नाम तमिळ साची कृति சொல்றோம் இல்லையோ ஸ்தயே சாச்சிண்டா साची साची कृति संस्कृत साची शब्दः साचीकृता नाम असाची साचीकृता नाम तिर्यकृता तलये साचिण्ड सायित्तल् वस्तुतः संस्कृत शब्दः पश्यन्तु
विवृण्वति विवृणोति विवृण्वति इति वि उपसर्गपूर्वक वृणु धातोः शत्रु प्रत्यये प्रथमा विभक्ति एकवचनं रूपं विवृण्वति विवृण्वत्यौ विवृण्वत्यः नाभ्यस्तात् चतुः इति सूत्रेण नुमागमस्य निवृत्तिः अत्र विवृण्वति ईकारान्त स्त्रीलिङ्गः शैलस्य सुता शैलसुता रमा इव आकारान्त स्त्रीलिङ्गः अपि अव्ययं भावः भावं द्वितीया भक्ति एकवचन रामः शब्दः इव भावशब्दः भावं रामम् अङ्गैः अङ्गेन अङ्गाभ्याम् अङ्गैः अङ्गमङ्गे अङ्गानि अङ्गशब्दः नपुंसकलिङ्गः तृतीया विभक्ति बहुवचनान्तः स्फुरद्बालकदम्बकल्पैः स्फुरन्श्चासौ बालकदम्बश्च बालश्चासौ कदम्बश्च बालकदम्बः स्फुरन्श्चासौ बालकदम्बश्च स्फुरद्बालकदम्बः तत्सदृशैः स्फुरद्बालकदम्बकल्पैः नाम अत्र ईषदसमाप्तौ कल्पप् देश्य देशीयरः इति सूत्रेण कल्पप् इति प्रत्ययः कृतः ईषत् कोञ्जुम इत्यर्थः अतः सारी कल्पैः इत्यस्य समान इत्यर्थः ईषदसमाप्तौ कल्पप् देश्य देशीय तत्समानैः इत्यर्थः स्फुरद्बालकदम्बकल्पैः नाम स्फुरद्बालकदम्बसमानैः इत्यर्थः तृतीया भक्ति बहुवचनं साचीकृता असाची साची संपद्यमाना साची संपद्यमाना नाम असाची साचीकृता साचीकृता च्वि इति प्रत्ययः अत्र भवति साचीकृता आकारान्त स्त्रीलिङ्गः प्रथमा भक्ति एकवचनान्तः चारुतरेण तृतीया भक्ति एकवचनान्तः चारु एव चारुतर चारु चारुतर चारुतम कंपैरेटिव डिग्री मध्ये चारुतर इति शब्दः भवति तर प्रत्ययः भवति तदनन्तरं तृतीया भक्ति एकवचनम् अतिशयेन चारु चारुतर तेन चारुतरेण तृतीया भक्ति एकवचनं तस्थौ ष्ठा गति निवृत्तौ इति धातुः तिष्ठति इति भवति खलु तस्य पुनः लिटि तस्थौ तस्थतुः तस्थुः इति रूपं प्रथमपुरुष एकवचनं मुखेन मुखं मुखे मुखानि तृतीया भक्ति एकवचनं पर्यस्त विलोचनेन पर्यस्तानि च तानि विलोचनानि पर्यस्त विलोचनानि तेन पर्यस्त विलोचनेन अथवा पर्यस्ते तं विलोचनं या सत्यं पर्यस्तेन पर्यस्तं विलोचनं यस्याः नैव पर्यस्तं च तत् विलोचनं पर्यस्तविलोचनं तेन पर्यस्तविलोचनेन सत्यं तदेव तृतीया भक्ति एकवचनान्तः शैलसुता अपि स्फुरद्बालकदम्बकल्पैः विकसत् कोमलनीपसदृशैः विकसति नाम ब्लॉसमिंग कोमल सॉफ्ट पुष्पसदृशैः पुलकितैः इत्यर्थः पुलकाङ्कितम् इति वदामः खलु शरीरे पुलकितैः इत्यर्थः हारिपुलेशन् इत्यर्थः ईषदसमाप्तौ इति इत्यादिना कल्पप्रत्ययः अङ्गैः भावं रत्याख्यं रतिभावं विवृण्वति प्रकाशयन्ति चारुतरेण पर्यस्तविलोचनेन नाम व्रीडा विभ्रान्तनेत्रेण मुखेन व्रीडा नाम लज्जा विभ्रान्तनेत्रेण भयेन भ्रान्तः भ्रान्तं तस्याः नेत्रम् अतः विभ्रान्तनेत्रेण मुखेन भ्रान्तं नेत्रं यस्याः सा भ्रान्तनेत्रा अत्र मुखशब्दस्य विशेषं खलु विभ्रान्तनेत्रेण मुखेन असाची साची सम्पद्यमाना साचीकृता तिर्यकृता तिर्यक् नाम तिर्यगर्थे साची तिरः इत्यमरः तस्थौ स्थितवती क्रिया व्यक्तं लज्जया मुखं साचीकृत्य स्थिता इत्यर्थः न केवलं हरस्यैव देव्याः अपि उदितः रतिभावः परमेश्वरस्यापि रतिभावः देव्याः अपि रतिभावः उत्पन्नः इति परस्परं द्वयोः रतिभावः द्वाभ्यां श्लोकाभ्याम् अभिव्यज्यते the daughter of the mountain too betraying her emotion by limbs that looked like the blooming kadamba flowers on account of the hair standing on end stood with a half averted face lovelier still and charutarena still ityasya with the eyes agitated through shyness. Thank you.